Don't forget to like, comment, share and subscribe. Like this video to show your support. Leave a comment below. We'd love to hear your thoughts or questions. Share this video with friends who might enjoy it. And don't forget to subscribe and turn on notifications so you never miss an update. Your support means everything to us. Thank you. इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम् प्रवाचकः जतिन शर्मा। आदौ मुख्य वार्ताः। दिल्ली विधानसभा निर्वाचनार्थं दिनद्वयम् अवशिष्टम्। उत्तरान्तरे मतदातॄन् आक्रष्टुं राजनैतिकदलानि जीवगत्या प्रयासरतानि सन्ति। कनाडा देशस्य प्रधानमन्त्री जस्टिन ट्रूडो अमेरिका देशात् कनाडा देशे आगतेषु 55,100 बिलियन डॉलर मितेषु वस्तुषु 25% शुल्कं स्थापयितुं घोषणां कृतवान्। चीन मेक्सिको देशौ स्वीय आयातेषु शुल्कम् आरोपितार्थम् अमेरिका देशस्य निर्णयस्य विरोधम् अकुरुताम्। अशेषे हि देशे बसन्तपञ्चम्याः सरस्वती पूजायाश्च पर्व हर्षोल्लासेन आमान्यते। राष्ट्रपति पदासीना द्रौपदी मुर्मुः प्रधानमन्त्री नरेन्द्र मोदी च अवसरेऽस्मिन् देशवासिभ्यः शुभकामनां प्रकल्पितवन्तौ। अपि च भारतेन मलेशियायाः कुआला लम्पुर स्थले बायुमास ओवल इत्यत्र निर्णायकस्पर्धायां दक्षिणाफ्रिका दलं 9-स्तोभैः पराजितम्। अथ वार्ताः विशदीकृत्य। दिल्ली विधानसभा निर्वाचनार्थं दिनद्वयम् अवशिष्टम्। अत्रान्तरे मतदातॄन् आक्रष्टुं राजनैतिकदलानि जवीयगत्या प्रयासरतानि सन्ति। आम आदमी पार्टी भाजपा कांग्रेस दलानां प्रमुखनेतारः स्वप्रत्याशिनां समर्थनाय निरन्तरं जनसभाः पथप्रदर्शनं च कुर्वन्तः सन्ति। वरिष्ठ भाजपा नेता प्रधानमन्त्री च नरेन्द्र मोदी अद्य अपराह्ने आर्के पुरम् इत्यत्र एकां जनसभां सम्बोधितवान्। दलस्य नेता केन्द्रीय मन्त्री च राजनाथ सिंहः राजेन्द्रनगर, चांदनी चौक, लक्ष्मीनगरेषु जनसभाः करिष्यति। अत्रान्तरे आम आदमी पार्टीति दलस्य संयोजकः अरविन्द केजरीवालः मुख्य निर्वाचनायुक्ताय पत्रं विलिख्य भाजपा कार्यकर्तॄणां दिल्ली आरक्षिबलाधिकारिणां च विरुध्य राजनैतिकाधिनियमस्य अन्तर्गतं कार्यजातस्य याचनां कृतवान्। कांग्रेस दलाध्यक्ष मल्लिकार्जुन खड़गे अपि मुस्तफाबाद निर्वाचन क्षेत्रे एकां जनसभां सम्बोधयिष्यति। कांग्रेस दलस्य वरिष्ठ नेता राहुल गांधी, प्रियंका गांधी च राष्ट्रिय राजधान्याः विभिन्न निर्वाचन क्षेत्रेषु जनसभाः करिष्यतः। 70 सदस्यात्मिकायै दिल्ली विधानसभायै निर्वाचनम् आगामि बुधवासरे भविष्यति। अथ मतगणना च अस्मिन् मासे 8 दिनाङ्के भविष्यति। प्रधानमन्त्री नरेन्द्र मोदी अवदत् यत् भारत इंडोनेशिया देशयोः सम्बन्धः न केवलं भूराजनीतिकपरः अपितु सहस्रवर्ष प्राचीनः अस्ति। इंडोनेशिया देशस्य जकार्ता नगरे श्री सनातन धर्म आलयम् इत्येतस्य महाकुम्भाभिषेकम् इत्यस्य अवधौ स्वीय सम्बोधने श्रीमोदिना उक्तं यत् भारत इंडोनेशिया देशौ संस्कृति, सभ्यता, आध्यात्मिकतानां च माध्यमेन सम्बद्धौ स्तः। प्रधानमन्त्री अवदत् यत् यदा कदापि कश्चन भारतीय इंडोनेशियायाः प्रम्बन्नन मंदिर सदृशे देवालये गच्छति तर्हि तं काशी केदारनाथयोः स्मरणं भवति। हमारा संबंध साझी आस्था का है, अध्यात्म का है। भारत से इंडोनेशिया जाने वाला कोई व्यक्ति जब प्रबानन मंदिर में हाथ जोड़ता है तो उसे काशी और केदार जैसी ही आध्यात्मिक अनुभूति होती। संस्कृत वार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज़ ऑन एआईआर चलदूरभाषीय तन्त्रांशे अपि समुपलब्धो भविष्यति। अथ महाकुंभ वार्ताः। रेलवे विभागः श्वः बसन्तपञ्चम्यां तृतीय अमृतस्नानावसरे प्रयागराजस्य विभिन्न रेलवे स्थानकेभ्यः 400 महाकुंभ विशेष रेलयानानि प्रचालयिष्यति।
अनेन लक्षाधिकाः तीर्थयात्रिणः निर्बाधतया यात्रां कर्तुं शक्ष्यन्ति। संस्कृतिमन्त्रालयेन आकाशवाण्याः सहयोगेन अद्य दिल्लीस्थे आकाशवाणी भवने विशेष शास्त्रीय संगीतकार्यक्रमस्य हर कंठ में भारत इत्यस्य शुभारम्भो विहितः। कार्यक्रमोऽयम् अद्यारभ्य फरवरी मासस्य 16 दिनाङ्कं यावत् प्रतिदिनं प्रातः 9:30 10:30 यावत् 21 आकाशवाणी केन्द्रेषु सजीवतया प्रसारयिष्यते। अस्य कार्यक्रमस्य उद्घाटनं संस्कृतिमन्त्रालयस्य सचिवः अरुणीश चावला एवं प्रसारभारत्याः मुख्यकार्यकारी अधिकारी गौरव द्विवेदी इत्येतौ विहितवन्तौ। अत्रावसरे आकाशवाण्याः महानिदेशिका डॉक्टर प्रज्ञा पालीवाल गौड़ इत्येषापि उपस्थिता आसीत्। संस्कृतिमन्त्रालयस्य सचिवेन अरुणीश चावला इत्यमुना प्रोक्तं यत् हरकण्ठ में भारत इत्येषः कार्यक्रमः भारतस्य युवा कलाकारेभ्यः देशस्य समक्षे स्वप्रतिभा प्रदर्शनार्थं मञ्चं प्रदास्यति। इसके तहत जो यंग आर्टिस्ट उनमें जो टैलेंट है उसको सेलेक्ट करना और उन्हें पुरस्कृत करना प्रारंभ किया और इसके माध्यम से देश के हर कोने से क्लासिकल, फोक, ट्राइबल हर जॉनर के जो स्टार आर्टिस्ट हैं चिन्हित किया गया है। प्रसारभारत्याः मुख्यकार्यकारी अधिकारिणा गौरव द्विवेदी इत्यमुना प्रोक्तं यत् अनेन पदक्षेपेण आकाशवाण्याः 21 केन्द्रेभ्यः 600 कलाकाराः स्वप्रतिभा प्रदर्शनार्थम् अवसरं प्राप्स्यन्ति। तेन जनाः कार्यक्रमश्रवणार्थं स्वप्रतिक्रिया प्रदर्शनार्थं च प्रोत्साहिताः। हर कंठ में भारत कार्यक्रम जो आज आरंभ किया गया है, आकाशवाणी के 21 केंद्रों से लगभग 600 से अधिक कलाकारों को मौका मिलेगा अपनी कला का, अपनी प्रतिभा का वो प्रदर्शन श्रोताओं के लिए कर सकें। तो मैं देश भर के श्रोताओं से आह्वान करना चाहूंगा कि हमारे इन केंद्रों से प्रसारित होने वाले कार्यक्रम को रोज सुबह 9:30 बजे सुने और अपनी प्रतिक्रिया भी हमें भेजें। आकाशवाण्याः महानिदेशिकया डॉक्टर गौड़ इत्यनया अस्य पदक्षेपस्य प्रशंसा कुर्वत्या कथितं यत् अयं संस्कृतिमन्त्रालयस्य अपूर्वप्रयासः वर्तते। अनेन न केवलं कलाकाराः अपितु आकाशवाण्याः श्रोतारः अपि वर्धिष्यन्ति। जो सेक्रेटरी कल्चर का जो एक विजन था कि पूरा देश में शास्त्रीय संगीत गूंजे और इसमें आकाशवाणी की एक प्रमुख भूमिका है, आकाशवाणी के कलाकारों की प्रमुख भूमिका है। जो लिसनरशिप होगी आकाशवाणी की, वो पुनः जो हम लोगों की गौरवशाली परंपरा है वो पुनः स्थापित होगी। बिहारे सर्वैरपि वर्गैः केन्द्रीय आयव्ययके विहित प्रावधानानां प्रशंसा कृता। उद्योगादारभ्य कृषिं यावत् सर्वविध क्षेत्रीय जनैः कथितं यत् अस्य वर्षस्य आयव्ययके बिहारस्य प्रमुखोल्लेखः विहितः। सर्वकारेण 25,200 षड्विंशति वित्तवर्षस्य च केन्द्रीय आयव्ययके 11.1 लक्षकोटि परिमितात्मकस्य पूंजीगत परिव्ययस्य लक्ष्यं संस्थापितम्। रक्षा रेलवे इत्यनयोः कृते उल्लेखनीय आयव्ययकस्य आवंटनेन सह रक्षार्थम् 81,000 6 लक्षमितात्मकरूप्यकाणि आवंटितानि। एकस्मिन् वर्तमान वित्तवर्षात् 9.53% यावत् वृद्धिः वर्तते। रेलवे सूचना प्रसार मन्त्रिणा अश्विनी वैष्णवेन प्रोदीरितं यत् 25,200 केन्द्रीय आयव्ययकेन विकसित भारताय दिशानिर्देशः प्रकल्पितः। अमेरिका देशस्य राष्ट्रपतिना डोनाल्ड ट्रम्प इत्यनेन मेक्सिको, कनाडा, चीन देशेभ्यः आयाते शुल्कम् आरोपितम्। राष्ट्रपतिना गतरात्रौ 3 कार्यकारी आदेशेषु हस्ताक्षरं कृतम्। मेक्सिको देशात् आयाते 25%, कनाडा देशात् आयाते 25%, ऊर्जास्रोतेषु 10% च शुल्कम् आरोपितम्। तत्र चीन देशात् आयाते अतिरिक्तं 10% यावत् शुल्कं स्थापयितुम् अनुमोदितम्। अनन्तरं प्रत्युत्तरे कनाडा देशस्य प्रधानमन्त्री जस्टिन ट्रूडो अमेरिका देशात् कनाडा देशे आगतेषु 55,100 बिलियन डॉलर मितेषु वस्तुषु 25% शुल्कं स्थापयितुं घोषणां कृतवान्। अद्य ओटावा नगरे वार्ताहर सम्मेलनं सम्बोधयन् ट्रूडो वर्यः मंगलवासरात् आरभ्य 30 बिलियन डॉलर मितेषु अमेरिका देशीय आयतेषु 25,100 बिलियन डॉलर मितेषु अमेरिका देशीय वस्तुषु समान शुल्कं स्थापयितुम् उद्घोषितवान्। अशेषे हि देशे अद्य बसंत पंचम्याः सरस्वती पूजायाश्च पर्व हर्षोल्लासेन आमान्यते। अवसरेऽस्मिन् जनाः भगवत्याः श्री सरस्वती देव्याः पूजनं कुर्वन्ति। बसंत पंचम्याः इदं पर्व बसंतागमनस्य, नवऋतोः प्रकृतेश्च सौन्दर्यं संसूचयति। राष्ट्रपति पदासीना द्रौपदी मुर्मु एवं प्रधानमंत्री नरेंद्र मोदी च अवसरेऽस्मिन् देशवासिभ्यः शुभकामनां प्रकल्पितवन्तौ।
भारतेन मलेशियायाः कुआलालम्पुरस्थले बायुमास ओवल इत्यत्र निर्णायकस्पर्धायां दक्षिणाफ्रीकादलं 9-2 पराजितम् इति वार्ताः।